श्री गुरुभ्यो नमः। श्री लक्ष्मी रमणं नौमि गौरी रमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। भूषणसारः स्फोटनिर्णयः। तत्र पूर्वतनपाठपङ्क्तिः एवमस्ति। तत्रैव घटकर्मकमानयनमिति बोधे घटार्थकप्रातिपदिकोत्तरं कर्मत्ववाचकविभक्तेः ततो धातोः ततः आख्यातस्य समभिव्याहारः कारणम् इति कार्यकारणभावज्ञानवतः बोधात् तज्ज्ञानमपि हेतुः इति चेत् तर्हि सिद्धो वाक्यस्फोटः इति तावत्पर्यन्तं पाठितं। ततः उत्तरमपि पाठितम्। अस्याः पङ्क्तेः अयमर्थः। घटमा इतः पूर्वं तावत् पदस्फोटपर्यन्तं विचारः कृतः। पुनः वक्तव्यस्य आवश्यकता नास्ति। तत्र एकस्मिन् वाक्ये बहूनि पदानि प्रयुज्यन्ते। श्रोता तानि तानि पदानि क्रमेण शृणोति। तदनन्तरं तस्य कश्चन बोधः भवति। घटः इत्युक्ते श्रोतुः यः बोधः भवति तदपेक्षया विलक्षणः बोधः घटमानय इत्यतः भवति। इत्युक्ते घटम् इत्युक्ते अन्यः बोधः, आनय इति कालान्तरे पृथगुच्यते, तदानीम् अन्यः बोधः। परन्तु एकस्मिन्नेव समये सन्दर्भे प्रकरणे घटमानय इति यदा वदति तदानीं यः बोधः सः विलक्षणः भवति। कीदृशबोधः? घटकर्मकं त्वत्कर्तृकम् आनयनम् इति एवं रीत्या बोधः भवति। इदानीं घटम् इति यदा पृथग् उच्चरितं स एव शब्दः घटमानय इत्यत्रापि अस्ति। आनय इति यदा यथा पृथग् उच्चरितं तथैव शब्दः घटमानय इत्यत्रापि विद्यते। एवञ्च तावेव शब्दौ अत्रापि। तत्र तावत् शब्दौ पृथक् पृथक् अनुभूतौ, अत्र तावत् शब्दौ अनुस्यूततया अनुभूतौ, तावदेव भेदः। परन्तु तावेव शब्दौ। परन्तु ताभ्यां शब्दाभ्यां पृथक् पृथक् श्रुताभ्यां भिन्नभिन्नप्रकरणेषु श्रुताभ्यां बोधः विलक्षणः। अयं बोधः विलक्षणः। किमर्थम् इति पृष्टे तदानीं कश्चन वदति घटमानय घटकर्मकं त्वत्कर्तृकम् आनयनम् इत्येवं रीत्या यदि बोधः कार्यरूपबोधः अपेक्ष्यते तर्हि कारणरूपशब्दप्रयोगः वा भवतु, शब्दस्य श्रवणं वा भवतु, शब्दप्रयोगः शब्दश्रवणं न केवलम् एतद्वयं पर्याप्तम्, अपि तु प्रयुक्ते तस्मिन् शब्दे एतादृशधर्मः कश्चन अपेक्ष्यते इति तदपि तज्ज्ञानमपि कारणम् इति वक्तव्यं। कः सः इत्युक्ते प्रथमम् इदानीं कीदृशकार्यम् अपेक्ष्यते? घटकर्मकं त्वत्कर्तृकम् आनयनम् इति एवं यदि बोधः अपेक्ष्यते तर्हि घटपदार्थबोधकप्रातिपदिकं प्रयोक्तव्यं। तदनन्तरं तत्र कर्मबोधकः प्रत्ययः प्रयोक्तव्यः। तदनन्तरं कश्चन धातुः प्रयोक्तव्यः। कश्चन इत्युक्ते निधातुः एव अत्र। तदनन्तरं तावत् आख्यातं प्रयोक्तव्यम् इति एवं नियमः स्यात्। तादृशनियमज्ञानम् अस्य स्यात्।
नियमः स्यात् तादृशनियमानुरोधेन प्रयुक्ता शब्दं प्रयुक्तवान् स्यात् तादृशशब्दस्य श्रवणं श्रोत्रा कृतं स्यात् तस्मिन् शब्दे अयं धर्मः इत्युक्ते घटपदार्थबोधकप्रातिपदिकं प्रयुक्तं तदनन्तरं कर्मबोधकः प्रत्ययः प्रयुक्तः ततः परम् धातुः प्रयुक्तः ततः परम् आख्यातं प्रयुक्तम् अस्मिन् वा शब्दे शब्दः नाम वाक्यरूपः शब्दः अस्मिन् वाक्ये एतत् सर्वम् अस्ति इति ज्ञानं कस्य स्यात् श्रोतुः स्यात् तादृशज्ञाने सति तस्य एवं बोधः भवति एवञ्च तादृशज्ञानं कुत्र नास्ति इत्युक्ते पृथक् पृथक् यदा घटम् इति कदाचित् प्रयुक्तं यदा आनय इति पृथक् प्रयुक्तं तयोः शब्दयोः विषये तादृशज्ञानं प्रयोक्तुः नास्ति इति कारणात् श्रुताभ्यां भिन्नभिन्नप्रकरणयोः ताभ्यां शब्दाभ्यां तादृशबोधः न भवति इति वक्तव्यम् इति सः वदति। तदानीं वैयाकरणः वदति तर्हि तदेव वाक्यस्फोटः इति वयं वदामः इति वदति वैयाकरणः। तत्रैव घटकर्मकमानयनम् इति बोधे इत्युक्ते सः किं वदति तत्र पदेषु एव शक्तिः विद्यते वाक्येषु शक्तिः नास्ति इति सः वदति। वाक्येषु यदि पृथक् शक्तिः नास्ति तर्हि कथं वा श्रुतात् वाक्यात् विलक्षणबोधः भवति इति पृष्टे शक्तिमतेषु पदेषु एव शक्तिविशिष्टेषु पदेषु एव यदि एतादृशधर्मः इत्युक्ते प्रयुक्तेषु तेषु शब्देषु एतादृशस्वभावः कः स्वभावः इत्युक्ते घटपदार्थबोधकं प्रातिपदिकं प्रयुक्तं स्यात् ततः परं कर्मत्वबोधकः प्रत्ययः प्रयुक्तः स्यात् इत्येवम् अधिकतया इति अयमपि स्वभावः धर्मः यदि तेषु पदेषु इत्युक्ते वाक्य अवयवीभूत पदेषु अथवा पदानां समुदाये यदि अधिकतया एतादृशप्रकारोऽपि भासते तदानीं तेषु एव पदरूपेषु शब्देषु अथवा तैः एव पदरूपैः शब्दैः एतादृश अर्थबोधः भवेदेव इति सः वदति। तदानीं वैयाकरणः वदति यदि एतादृशप्रकारता तत्र विद्यते इति वदसि तर्हि तादृशप्रकारविशिष्टत्वमेव वाक्यमिति वयं वदामः। भिन्नभिन्नशब्देषु एतादृशप्रकारता विशिष्टत्वं भिन्नशब्देषु न भवति तदर्थेषु तत् यदि भवति तदानीं तदेव वाक्यं तादृश अर्थबोधकत्वविशिष्टः एव किं भवति वाक्यम् इति उच्यते। अवगतं वा? श्रमः नास्ति किल इति वैयाकरणः वदति। अवगतम्? एवञ्च पृथक् तर्हि तत् पृथक् वाक्यत्वेन पृथक् किं शक्तिमत्वेन अङ्गीक्रियताम् एवञ्च वाक्येषु पृथक् शक्तिः अस्ति इति तथैव अङ्गीक्रियताम्। किमर्थं शक्तिः नास्ति परन्तु एतादृशधर्मः यदि स्यात् तर्हि विलक्षणः अर्थबोधः तत् कथं किमर्थम् इति पृच्छति वैयाकरणः। तत्रैव घटकर्मकमानयनमिति बोधे घटार्थकप्रातिपदिकोत्तरं कर्मत्ववाचकविभक्तेः कर्मत्ववाचकविभक्तिः इति वदति, कर्मत्वद्योतकः इति न वदति। एवञ्च तत्र विभक्तिप्रत्ययाः वाचकाः वा द्योतकाः वा इति पृष्टे तत्र पक्षद्वयं विद्यते। तत्र एवं व्यवहरेयुः। किञ्च तदीयपक्षः एव अत्र अनूद्यते। तदेव तदीयपक्षः एव अनूद्यते। कर्मत्व इत्यपि प्रयुक्तं वाचक इत्यपि प्रयुक्तं यतः इतरेषां मते तावत् विभक्तिप्रत्ययस्य द्योतकत्वम् इति न, विभक्तिप्रत्ययाः वाचकाः इति। अतः
तस्य वाक्यमेतत् अतः भ्रमः न कर्तव्यः कर्मत्ववाचकविभक्तेः ततो धातोः ततः आख्यातस्य समभिव्याहारः कारणम् अत्रापि पश्यतु कर्मत्ववाचकविभक्तेः ततः धातोः इति विद्यते किल तर्हि नियमेन कर्मवाचकपदोत्तरमेव धातुः प्रयोक्तव्यः इति न आनय घटमित्यपि वक्तुं शक्नुमः घटमानय इत्युक्ते एव घटकर्मकं त्वत्कर्तृकम् आनयनम् इति बोधः आनय घटम् इत्युक्ते तादृशबोधः न इति न अतः अस्मिन् वाक्ये ततः इति विद्यते किल तत्तावत् सामान्यतया प्रयुज्यते अवगतं ततः धातोः इति एवं समभिव्याहारस्य आवश्यकता न तत आख्यातस्य तत्र अवश्यं तथैव प्रयोक्तव्यम् एवञ्च पश्यतु इतरप्रमाणानि आधारीकृत्य एव श्रुतस्य वाक्यस्य अर्थनिर्णयः अस्माभिः क्रियते इदानीम् एकमेव वाक्यम् अत्रैव ततः धातोः इति अपि अस्ति अत्रैव ततः आख्यातस्य इत्यपि अस्ति प्रथमस्य ततः इत्यस्य तावत् तात्पर्यं नास्ति इति वदामः द्वितीयस्य ततः इत्यस्य तात्पर्यम् अस्ति इति वदामः एवञ्च प्रमाणान्तरम् अस्माकम् अनुभवान्तरं विद्यते किल इत्युक्ते प्रामाणिकः अनुभवः तादृश प्रमाणान्तरम् आधारीकृत्य एव लोके इदानीम् अनुभूयमानानां विषये निर्णयः क्रियते अर्थनिर्णयः सर्वत्र एवमेव प्रसङ्गादुक्तं मया इति कार्यकारणभावज्ञानवतः तर्हि किं पदेषु एव शक्तिः प्रकृते तावत् पदयोः एव शक्तिः विद्यते घटमानयम् इति तावत् समुदाये शक्तिः नास्ति तथापि शक्तिमत् पदयोः एतादृश कारणम् अपेक्षते पदयोः इति सप्तमी द्विवचनं शक्तिमत् पदयोः अथवा प्रकृते द्वे पदे स्तः इति कृत्वा पदयोः इति मया प्रयुक्तम् अथवा शक्तिमत् पदेषु अधिकतया यदि एतादृशं कारणं स्यात् कारणत्वं यदि स्यात् तदानीमेव वाक्यार्थबोधः अतः पृथक् शक्तिकल्पनस्य आवश्यकता नास्ति इति सः वदति किं संसर्गविधया भासते संसर्गविधया भानार्थं किं कारणम् एतादृश समभिव्याहारः कारणं समभिव्याहाररहितैः पदैः स्वस्वार्थाः एव बोध्यन्ते तादृशसमभिव्याहारविशिष्टपदैः एतादृश किं संसर्गविधया पदार्थानां भानं भवति पदैः भानं भवति इति कार्यकारणभावज्ञानवतः तत्र पदैः भानं तावत् स्वतः न भवति तेषु पदेषु एतादृश कारणत्वम् अस्ति इति ज्ञानम् अस्माकं स्यात् तादृश कारणत्वविशिष्टत्वेन तेषां पदानां यदा उपस्थितिः भवति तदानीमेव ज्ञानम् अत एव कार्यकारणभावज्ञानवतः बोधात् ज्ञानमपि हेतुः किं ज्ञानम् इत्युक्ते किमर्थं विलक्षणबोधः भवति इति प्रश्नः तदानीं पृथक् पृथक् प्रयुक्तेषु पदेषु इत्युक्ते तादृशपदविषये तादृशज्ञानं नास्ति किमर्थं ज्ञानं नास्ति सः धर्मः न समभिव्याहारविषयत्वं नास्ति अवगतं वा घटम् इति यदा पृथक् शृणोति तदानीं तस्मिन् पदे समभिव्याहारः पूर्वोक्तसमभिव्याहारः नास्ति अथवा समभिव्याहारविषयत्वं तस्मिन् पदे नास्ति आनय इति पदेपि तादृशसमभिव्याहारविशिष्टत्वं नास्ति इति ज्ञानमपि अस्माकम् अस्ति अथवा अस्ति इति ज्ञानं नास्ति तस्मिन् पदे तादृशसमभिव्याहारविशिष्टत्वम् अस्ति इति ज्ञानं नास्ति किमर्थं नास्ति तत्
तत्र अर्थः नास्ति इति कृत्वा ज्ञानं नास्ति। ज्ञानं नास्ति इति कदा भवति इत्युक्ते यदा विषयः नास्ति तदानीं ज्ञानं न भवति। अन्यत्र तावत् सत्यपि विषये तत्र प्रवृत्त्याद्यभावे अस्य ज्ञानं न भवति। प्रवृत्त्याद्यभावे अथवा प्रतिबन्धसत्त्वे ज्ञानं न भवति। प्रकृते तावत् प्रतिबन्धः इत्यादिकं मास्तु, तत्र तादृशसमभिव्याहारविषयत्वं नास्ति इति कारणात् तज्ज्ञानं नास्ति। अवगतं वा? ज्ञानं नास्ति इति कृत्वा तस्मात् यद्यपि शक्तिः विद्यते, सः किं वदति, यद्यपि शक्तिः विद्यते तथापि कारणान्तरमपि न केवलं शक्त्या बोधः, कारणान्तरम् अपेक्षते, पृथक् शक्तिकल्पनं मास्तु इति तावदेव वदति। वैयाकरणः वदति तदेव वाक्यशक्तिः इति वयं ब्रूमः। अवगतं वा? स्पष्टं? तज्ज्ञानमपि हेतुः इति चेत् तर्हि सिद्धः वाक्यस्फोटः। इदानीं घटादिपदार्थबोधे बोधकतारूपपदशक्तिज्ञानकार्यकारणभावस्य इव सः वदति, ननु तव आग्रहः एव विद्यते, पदे एव शक्तिः स्वीकर्तव्या, वाक्ये शक्तिः न स्वीकर्तव्या इति आग्रहः एव श्रूयते। पश्यतु, यदि एवं समभिव्याहारज्ञानमेव अर्थविषयकज्ञानं प्रति हेतुः इति वदसि, पुनः वदामि, अर्थविषयकं यत्किञ्चिदर्थविषयकज्ञानं यदि अपेक्ष्यते तर्हि एतादृशसमभिव्याहारज्ञानं कारणम् इति यदि त्वया उच्यते, कुत्र उच्यते त्वया? वाक्यविषये उच्यते। यदि तथा उच्यते तर्हि पदार्थविषयेपि एवमेव भवेत्। पदार्थविषयेपि एतादृशसमभिव्याहारज्ञानं यदि कारणं तर्हि तादृशपदार्थविषयकबोधः भवति इति वक्तुं शक्नुमः। इत्युक्ते पदशक्तिः इति काचन पृथक् नाङ्गीकर्तव्या इति वैयाकरणः वदति। इत्युक्ते कथम्? इदानीं घटपदार्थविषयक घटरूप अर्थबोधकप्रातिपदिकोत्तरं सुविभक्तेः सुविभक्तिसमभिव्याहारज्ञानं कारणं किं प्रति इत्युक्ते तत्र घटपदार्थविषयकबोधं प्रति। घटपदार्थविषयकबोधः अन्यः, समभिव्याहारज्ञानमिति अन्यत्। ज्ञानात् ज्ञानं भवति, एवमेव बहुवारम् उक्तवान् अहं। कारणज्ञानम् अपेक्ष्यते, तर्हि कारणज्ञानमेव पर्याप्तम्। इत्युक्ते शक्तिज्ञानम् आवश्यकं न, परन्तु शक्तिज्ञानं त्वया स्वीक्रियते। शक्तिज्ञानं न, शक्तिः स्वीक्रियते पदविषये। सः इदानीं पश्यतु, त्वं किं वदसि पदशक्तिविषये? त्वं किं वदसि? घटादिपदार्थबोधे बोधगतारूपपदशक्तिज्ञानकार्यकार। इदानीं तावत् तव प्रश्नः तावत् किमर्थं तावत् विभक्तिपर्यन्तम् अनुगमनं किमर्थमिति। तत्यजतु तत्र किं वक्तव्यं? घट इत्यत्र पुनः समभिव्याहारः घ आ ट आ इति एतादृशसमभिव्याहारः कारणम् इति तथा वक्तव्यं किल? तत्र अर्थबोधकत्वम् अस्ति इति किम् आधारीकृत्य निश्चीयते? अनुपूर्विज्ञानम् आधारीकृत्य एव किल? तदपि पश्यतु। इदानीं नदी इति प्रयुज्यते, दीन इति प्रयुज्यते। नदी इत्यस्मिन् प्रातिपदिके अर्थान्तरविषयक बोधकत्वम् अस्ति। दीन इत्यत्र अर्थान्तरविषयकबोधकत्वम् अस्ति। एवञ्च तर्हि अनुभूर्विज्ञानम् अपेक्षते। इदानीं कश्चन नदी इति, एवञ्च तदपि वदतु पृथक् शक्तिः इति किमर्थं? परन्तु त्वया न तथा नाङ्गीक्रियते। त्वया किम् उच्यते इत्युक्ते घटपदार्थविषयक इत्युक्ते पदार्थज्ञानं प्रति किं कारणम् इत्युक्ते शक्तिज्ञानं कारणम्।
इति त्वया उच्यते। तत् पश्यतु, घटादिपदार्थबोधे बोधकतारूपपदशक्तिज्ञानकार्यकारणभावस्य इव। केवलं प्रातिपदिकं मया तावत् समभिव्याहारः इति विभक्तिप्रत्ययः उक्तः, तत् त्यज्यतां, केवलं एतत् स्वीक्रियतां, किं प्रातिपदिकं स्वीक्रियतां। घटादिपदार्थबोधे इत्युक्ते घटादिपदार्थविषयकबोधः कार्यं, तादृशकार्यं प्रति कीदृशं कारणम् अपेक्षते, तस्मिन् पदे बोधकतारूपा शक्तिः अस्ति इति यत् ज्ञानं तत् कारणं। तर्हि तस्य तात्पर्यं किं? यदि यत्किञ्चित् विषयकः, यत्किञ्चिदर्थविषयकः बोधः अपेक्ष्यते, यस्मात् शब्दसमुदायात् यदर्थविशेषविषयकबोधः अपेक्ष्यते, तस्मिन् शब्दसमुदाये तादृश अर्थविशेषविषयकज्ञानकारणत्वं विद्यते इति ज्ञानम् अपेक्षते, कारणताज्ञानम् अपेक्षते। एवमेव किल त्वया उच्यते। तर्हि तदेव वाक्यविषये, वाक्ये कीदृशः बोधः अपेक्षते इत्युक्ते, वाक्ये कीदृश अर्थविशेषविषयकबोधः अपेक्षते इति पृष्टे घटकर्मकं त्वत्कर्तृकम् आनयनम् इति एतादृश अर्थविशेषविषयकबोधः अपेक्षते। तर्हि तादृश अर्थविशेषविषयकबोधं प्रति कारणत्वं तस्मिन् शब्दसमुदाये इत्युक्ते घटमानय इति तस्मिन् शब्दसमुदाये विद्यते इति ज्ञानम् अपेक्ष्यते इति कार्यकारणभावः कल्पनीयः। तर्हि तदेव किमित्युच्यते, वाक्यशक्तिः इति उच्यते, तदुच्यताम् इति। घटादिपदार्थबोधे बोधकतारूपपदशक्तिज्ञानकार्यकारणभावस्य इव विशिष्टवाक्यार्थबोधे, विशिष्ट इति किमर्थम् इत्युक्ते तत्र पदैः तावत् केवलं तत्तत् पदार्थविषयकज्ञानं भवति, पृथक् पृथक् पृथक्। तेषां पदार्थानां तावत् परस्परं संसर्गः अपेक्ष्यते। तादृशसंसर्गविशिष्टत्वेन पदार्थज्ञानं कुत्र अनुभूयते? पदे, वाक्ये एव अनुभूयते, न तु पदे। अतः वाक्यार्थः किं रूपः अस्ति? विशिष्टरूपः अस्ति, संसर्गविशिष्टः अस्ति, इतर तत्तत्पदार्थैः संसृष्टः अस्ति। वाक्यार्थबोधे पदसमभिव्याहाररूप वाक्यनिष्ठबोधकतारूपवाक्यशक्तिज्ञानस्य हेतुत्वकल्पनम् उचितम्। पदसमभिव्याहाररूपवाक्य, वाक्यस्य स्वरूपं किं? पदसमभिव्याहारो वाक्यं। पदानां तावत्, परन्तु केवलपदानां न, तत्र उचितपदानां, समर्थपदानां एवं वक्तव्यं। केवलं पदानि अमरकोशे यथा पठ्यन्ते तथा समभिव्याहारः नास्ति, परस्परान्वयोचितपदसमभिव्याहाररूपवाक्यं। तादृशवाक्यनिष्ठबोधकता, वाक्ये किम् अस्ति? बोधकताशक्तिः विद्यते। एवञ्च तदेव किमित्युच्यते? वाक्यशक्तिः इत्युच्यते। तादृशज्ञानस्य अपि हेतुत्वं पदविषये यथा वा तादृशज्ञानं, बोधकताज्ञानम् आवश्यकमिति त्वया उच्यते, तथा वाक्यविषयेपि तदङ्गीकारः एव उचितः इति वदति। तदनन्तरं शक्तिः नाम का इत्युक्ते शक्तिलक्षणं वदति। तर्हि पदार्थविषयकबोधजनकत्वं शक्तिः इति मास्तु, अर्थविषयकबोधजनकत्वं विद्यते, तदेव अर्थोपस्थापकज्ञान विषय शब्दवृत्तिज्ञानकारणत्वस्यैव शक्तित्वात्। शक्तिः नाम का इत्युक्ते
शब्दवृत्ति एवं स्वीकुरु शक्तिः नाम का इति पृष्टे शब्दवृत्तिः शक्तिः केवलं पदवृत्तिः शक्तिः वाक्यवृत्तिः शक्तिः इति पृथक् मास्तु शक्तिः कुत्र अस्ति शब्दे अस्ति शक्तिः वृत्तिः नाम वर्तते इत्येव किल तत्र शक्तिः कुत्र अस्ति इति पृष्टे शब्दे विद्यते इति स्वीकुरु शब्दे विद्यते इति स्वीकृते किं भवति पदेपि विद्यते इति भवति वाक्येपि भवति एवञ्च शब्दवृत्ति शक्तिः शब्दे शक्तिः विद्यते शब्दे शक्तिः विद्यते इति अङ्गीकारादेव कस्मिंश्चित् शब्दे काचन शक्तिः विद्यते इति ज्ञानादेव सामान्यज्ञानादेव अर्थबोधः न भवति एवञ्च बोधकारणता तस्मिन् शब्दे विद्यते इति अस्माकं ज्ञानं श्रोतुः ज्ञानम् अपेक्षते तदेव किम् इत्युच्यते शक्तिज्ञानम् इति वयं वदामः तत् पश्य ग्रन्थे पश्य शब्दवृत्तिज्ञानं नाम शब्दे कारणता विद्यते शक्तिज्ञानं ज्ञानकारणत्वस्यैव शक्तित्वात् पश्यतु एतावत्पर्यन्तम् इतरत्र तावत् शक्तिः कुत्र विद्यते इति पृष्टे अस्माभिः किम् उक्तं शक्तिः नाम का इत्युक्ते शब्दनिष्ठा शक्तिः इति परन्तु अस्यां पङ्क्तौ किम् अस्ति शब्दनिष्ठा या शक्तिः शब्दनिष्ठा या कारणता विद्यते तादृशकारणता ज्ञानं विद्यते किल तत्र एव शक्तिः इति शब्दः अत्र प्रयुक्तः शब्द वृत्ति ज्ञान कारणत्वस्यैव शक्तित्वात् शब्दे कारणता विद्यते इति यत् ज्ञानं विद्यते तस्मिन् ज्ञाने किं विद्यते कारणत्वं विद्यते किं इदानीम् अवधानम् अस्ति वा सामान्यतया अहं वदामि इदानीं तावत् घटमानय इति अस्मिन् समये षड्वादनसमये कश्चन प्रयुङ्क्ते इदानीं मम किं ज्ञानम् अस्ति प्रथमं शब्द उपस्थितिः भवति एवं घटमानय इति केवलं शब्दोपस्थितिः भवति उपस्थितात् एवञ्च इदानीं किम् अस्ति इत्युक्ते प्रयुक्त शब्दविषयकज्ञानं न तु शब्दार्थविषयकज्ञानं प्रयुक्तशब्दविषयकज्ञानं यदि विद्यते तदेव पर्याप्तं तदर्थविषयकबोधं प्रति इति वक्तुं न शक्नुमः पूर्वमेव एते शब्दाः श्रुताः स्युः एवञ्च तेषां सहकारः अपेक्षते इत्युक्ते शक्तिज्ञानं वयं वारं वारं वदामः इदानीं पङ्क्तिं पश्य इदानीम् अर्थोपस्थापकः कः इत्युक्ते ज्ञानम् इत्युक्ते इदानीं सम्यक् शृणु इदानीं कः शब्दः श्रुतः अस्मिन् षड्वादने घटमानय इति शब्दः श्रुतः नाम श्रुतः इति शब्दस्य कः अर्थः घटमानय इति एतादृशशब्दविषयकज्ञानं जातम् इत्यर्थः एवञ्च तदेव ज्ञानं किं भवति इदानीम् अर्थोपस्थापकं भवति अवगतं वा षड्वादने घटमानय इति प्रयुक्तवान् तदानीं घटमानय इति तादृशशब्दविषयकज्ञानं श्रोतुः जातं तस्मात् ज्ञानादेव घटकर्मकं त्वत्कर्तृकम् आनयनम् इति बोधः इतः परं भविष्यति तज्ज्ञानं कीदृशं भवति इति वदति अर्थोपस्थापकज्ञानविषय अस्मिन् अस्य ज्ञानं विद्यते किल अस्य ज्ञाने कः विषयः भवति इत्युक्ते
घटमानय इति अयं शब्दः एव विषयः भवति। शब्दवृत्ति तस्मिन् शब्दे किमस्ति? शब्दवृत्ति ज्ञानम् एतादृश अर्थोपस्थापकं प्रति कारणत्वं तस्मिन् शब्दे विद्यते इति ज्ञानं मम पूर्वं स्यात्। शब्दवृत्ति ज्ञान कारणत्वस्यैव तदेव ज्ञानं कारणम् इति वदति। इदानीं तावत् कारणम् इति कारणत्वं कुत्र निवेशितं? ज्ञाने शब्दे वा ज्ञाने निवेशितं। शब्दवृत्ति ज्ञानकारणत्वस्यैव ज्ञाने यत् कारणत्वम् इत्युक्ते पश्यतु, तस्मिन् शब्दे शक्तिः विद्यते। शब्दे शक्तिः विद्यते इति कारणात् अस्य शब्दबोधः भवति वा? षड्वादने न भवति। तस्मिन् शब्दे शक्तिः विद्यते इति अस्य ज्ञानं स्यात्। तादृशज्ञानम् अस्मिन् क्षणे कथं भवति इति नागेशः पृच्छति। संस्काररूपेण किम् अन्तःकरणे भवेत् इति वदति। इदानीं कदाचित् घटमानय इति शब्दं श्रुतवान्। एवञ्च घटमानय इति शब्दस्य घटकर्मकं त्वत्कर्तृकम् आनयनम् इत्यर्थे शक्तिः विद्यते इति अस्य ज्ञानं जातं। तादृशज्ञानं संस्काररूपेण कुत्र विद्यते? अस्य अन्तःकरणे विद्यते। इदानीं तत्सदृशः शब्दः श्रुतः। श्रुतात् सः संस्कारः उद्बुद्धः भवति। एवञ्च तादृशसंस्कारः यस्मिन् अन्तरङ्गे भवति, यस्मिन् अन्तःकरणे भवति, अन्तरङ्गे इति उक्तं, यस्मिन् अन्तःकरणे भवति तस्मिन्नेव अन्तःकरणे इदानीं घटमानय इति तावत् शब्दज्ञानं जातम्। एवञ्च तत्र शक्तिज्ञानं यस्मिन् अन्तःकरणे जातं तस्मिन्नेव अन्तःकरणे तावत् शब्दोपस्थितिः अपि जाता इति कारणात् यदा समानाधिकरण्यं विद्यते तयोः तदानीमेव तव किं भवति? बोधः, शब्दबोधः भवति इति नागेशः मञ्जूषायां वदति। स्मरसि वा? अवगतम्। इदानीं तावत् किञ्चित् अहं व्याख्यां दृष्ट्वा अहं पङ्क्तिं परिष्करोमि। तच्च इदानीं प्रभा तच्च पदे एव न वाक्ये इति कश्चन वदति किल? इत्यत आह इत्युक्ते कुत्रचित् इत्यतः इत्युक्ते तत् मतं निराकर्तुमाह इत्यर्थः। அவன் உன்னை அடிக்கிறானே, நான் இங்கே வந்தடா அப்படின்னா அவன் உன்னை அடிக்கிறானே அதை தடுக்கிறதுக்காக வந்தேன்னு அர்த்தம். தடுக்கிறதுக்காக அவன் உன்னை அடிக்கிறானேன்னு நான் ஓடி வந்தேன்டா அப்படின்னா. உனக்கு அவார்டு கொடுக்குறானேன்னு நான் ஓடி வந்தேன்டா அப்படின்னா நானும் கொடுக்கலாமே அப்படின்றது அங்கே வந்து அனுகூலம், சிலது தடுக்கிறது இல்லையா? இத்யத ஆஹ அர்த்தோபஸ்தாபக இது அர்த்தஸ்ய சம்சர்கரூபஸ்ய பதார்த்தரூபஸ்ய வா அவகதம் வா? संसर्गरूपः वा अर्थः पदार्थरूपः वा अर्थः। इदानीं तावत् इदं लक्षणम् उभयत्र समानं भवति। उभयत्र इत्युक्ते पदविषये वा भवतु वाक्यविषये वा भवतु। वाक्यविषये अर्थः कीदृशः? संसर्गरूपः। पदविषये तावत् पदार्थरूपः। अवगतम्? अत एव उभयं प्रयुक्तं। संसर्गरूपस्य पदार्थरूपस्य वा अर्थस्य उपस्थापकम् उपस्थितिजनकम्। उपस्थापकं किम्? उपस्थितिजनकं किम् इत्युक्ते वयं किं वदामः? तत् पदमेव उपस्थितिजनकं, तत् वाक्यमेव उपस्थितिजनकम् इति सामान्यतया वदामः। तत् वाक्यमपि न पदमपि न, परन्तु तस्मिन् वाक्ये पदे तद्विद्यते इति यत् ज्ञानं तदेव। अवगतं वा? तदेव तन्न शक्तिग्रहः पूर्वत्र विद्यते। तव वाक्यं साधु एव। इदानीं पङ्क्तिः तावत् இந்த வாக்கியத்துக்கு என்ன அர்த்தம்னா சக்திகிரகத்தை சொல்லல. இதானீம் யஹ சப்தः ஸ்ருதः தாதृश शब्द विषयक ज्ञानम् इत्युक्ते शब्दोपस्थितिं वदति. अवगतं वा? இங்கே வந்து ரெண்டு இருக்கு. அர்த்தோபஸ்தாபக ஞானம் இருக்கு பாருடா. தஸ்மின் அம்சே தாவத் பதோபஸ்திதிः एव तत्र निर्दिश्यते. शक्तिग्रहः न पुरुजुदा क्रममा पोणोम
अवगतं संसर्गरूपस्य पदार्थरूपस्य वा उपस्थापकम् उपस्थितिजनकं यत् ज्ञानम् एवञ्च ज्ञानादेव किं भवति उपस्थितिः भवति तच्च ज्ञानम् इदानीं कीदृशं विद्यते पदविषयकं विद्यते अथवा वाक्यविषयकं विद्यते तत् कथं ज्ञायते अग्रिमपङ्क्तिं पश्यामि तस्य विषयः तस्य ज्ञानस्य विषयः कः इत्युक्ते इदानीं प्रयुक्ताः शब्दाः विषयः विषयतया भासमानः यः शब्दः तत्र वृत्तिः तत्र इत्युक्ते तस्मिन् पदे अथवा तस्मिन् वाक्ये वा किं विद्यते इत्युक्ते यस्य ज्ञानकारणत्वस्य आधेयता यस्य ज्ञानकारणत्वस्य इति विद्यते ज्ञानकारणत्वम् इत्युक्ते ज्ञानं प्रति कारणत्वम् इत्युक्ते तस्मिन् शब्दे किमस्ति घटकर्मकं त्वत्कर्तृकम् आनयनम् इति एतादृश अर्थम् एतादृश अर्थबोधं प्रति कारणत्वं तस्मिन् शब्दे विद्यते इति ज्ञानं विद्यते किल तत् ज्ञानम् एवञ्च तस्मिन् ज्ञाने किमस्ति तस्मिन् ज्ञाने किमस्ति अस्मिन् शब्दे कारणत्वं विद्यते इति तस्मिन् ज्ञाने अस्ति तर्हि इदानीं पूर्वं तावत् मया किम् उक्तं ज्ञानमेव कारणमिति उक्तं ज्ञाने एव कारणत्वं विद्यते इति उक्तम् इदानीं पङ्क्तिः कथं विद्यते इत्युक्ते तादृशज्ञानं विषयीभूतं विद्यते कारणत्वं ज्ञानविषयीभूतं कारणत्वं किं निष्ठम् इति पृष्टे प्रयुक्तशब्दनिष्ठम् परन्तु अन्य अधः वदामि अहम् इदानीं पाठयामि अधः आधेयता यस्य ज्ञानकारणत्वस्य तादृशं बोधजनकत्वमेव शक्तिः इदानीं किम् उक्तं बोधजनकत्वं किं निष्ठं शब्दनिष्ठं मया पूर्वं तावत् ज्ञानमेव शक्तिः इति उच्यते इति मया उक्तम् इदानीं तावत् एतत् ज्ञानकारणत्वस्य इति तावत् समस्तपदं प्रयुक्तं ज्ञानकारणत्वम् इत्युक्ते ज्ञानं प्रति कारणत्वं ज्ञानं प्रति यत् कारणत्वम् इदानीं पङ्क्ति इदानीं केनापि प्रकारेण प्रमेय अर्थविषयकज्ञानं भवति सः श्लाघ्यः एव परन्तु न केवलं तत् पर्याप्तं पङ्क्तिशः अर्थवर्णनं पङ्क्तिशः पङ्क्त्यनुरोधेन प्रमेयप्रतिपादनम् अपेक्षते आधेयता यस्य ज्ञानकारणत्वस्य समस्तं प्रयुक्तं तथा अतः तथैव त्यजामि ज्ञानकारणत्वम् इति यत् विद्यते तस्य ज्ञानकारणत्वस्य यः आधारः विद्यते ज्ञानकारणत्वं किं निष्ठं शब्दनिष्ठं तदेव आधेयता यस्य ज्ञानकारणत्वस्य अवगतं तत्र वृत्तिः आधेयता इति शब्दं त्यजतु तत्र वृत्तिः यस्य ज्ञानकारणत्वस्य इत्युक्ते ज्ञानकारणत्वमेव किमित्युच्यते आधेयम् उच्यते ज्ञानकारणत्वे किं विद्यते आधेयता विद्यते तर्हि आधेयता कुत्र भवति कस्मिंश्चित् आधारे किं विद्यते इत्युक्ते शब्दः एव पूर्वपङ्क्तिं पश्य तस्य विषयतया भासमानः यः शब्दः तत्र वृत्तिः आधेयता यस्य ज्ञानकारणत्वस्य तादृशम् इत्युक्ते तदेव शक्तिः तत् किं रूपं जनकत्वरूपं विद्यते तत् किं रूपं बोधजनकत्वं विद्यते तदेव इदानीम् अन्यदपि पश्यतु शब्दबोधस्थले
अर्थोपस्थापकं ज्ञानं द्विविधं घटपदं घटत्वप्रकारक घटविशेष्यक बोधजनकतावत् इत्यादि रूपं पदविशेष्यकं घटमानय इति वाक्यं त्वत्कर्तृक घटकर्मकानयनम् आनयन विषयक बोधजनकतावत् घटमानय इति वाक्यं तावत् त्वत्कर्तृक घटकर्मकानयन विषयक बोधजनकतावत् इत्युक्ते जनकतावत् कुत्र प्रयुक्तं वाक्यपरतया प्रयुक्तं इति वाक्यविशेष्यकम् अपरं तत्र आद्यज्ञानविषयः पदरूपः शब्दः द्वितीयज्ञानविषयश्च वाक्यरूपः शब्दः उभयविध शब्दवृत्ति च बोधजनकत्वं शक्तिः तदुक्तं तत्र संसर्गविषयकबोधजनकत्वरूपा शक्तिः वाक्ये तदेव मुख्यं संसर्गविषयकबोधजनकत्वरूपा शक्तिः वाक्ये किमर्थम् इत्युक्ते प्रकारताश्रय विशेष्यताश्रय विषयक बोधजनकत्वरूपा शक्तिः किमर्थं वाक्ये नाङ्गीक्रियते इत्युक्ते तादृशशक्तिः पदेषु अङ्गीकृता विद्यते अतः अतिरिक्तः कः इत्युक्ते केवलं संसर्गः एव अत एव संसर्गविषयक एवं च वाक्यस्य विषयः कः संसर्गः एव अवगतं संसर्गविषयकबोधजनकत्वरूपा शक्तिः वाक्ये प्रकारताश्रय विशेष्यताश्रय विषयकः प्रकारतायाः आश्रयः विशेष्यतायाश्च आश्रयः कः इदानीं तावत् घटत्वं किं विद्यते घटत्वं किं विद्यते प्रकारतया भासते एवं च प्रकारः कः घटत्वम् इति तत्र विषयता किन्निष्ठा विशेष्यता किन्निष्ठा घटनिष्ठा एवं च प्रकारताश्रयः कः प्रकारः कः घटत्वं प्रकारतायाः आश्रयः घटः एवं च प्रकारताश्रय विशेष्यताश्रय विशेष्यता किन्निष्ठा एवं च प्रकारताश्रय विशेष्यताश्रय विषयक एवं च घटः एव किं रूपः विद्यते घटपदार्थः तावत् प्रकारताश्रयः अपि विद्यते विशेष्यताश्रयः अपि विद्यते इति एतादृशज्ञानं कस्मात् भवति घटपदात् भवति तद्वदति प्रकारताश्रय विशेष्यताश्रय विषयक बोधजनकत्वरूपा शक्तिः कुत्र पदे अत्र बोधशब्देन उपस्थितिः गृह्यते त्यजामि तत्र अधः पश्यतु दर्पणं व्याख्यायां शब्दवृत्ति इति शब्दनिष्ठं यत् बोधकारणत्वम् इत्यर्थः कुत्र उपरि तावत् अर्थोपस्थापकज्ञानविषय शब्दवृत्तिज्ञान इति विद्यते किल शब्दवृत्तिज्ञान शब्दनिष्ठं शब्दवृत्ति इति पर्यन्तं शब्दवृत्तिज्ञान इति न शब्दवृत्ति इति पर्यन्तं शब्दनिष्ठं यत् बोधकारणत्वम् इत्युक्ते बोधं प्रति कारणत्वम् एवं च वृत्तिशब्दस्य कुत्र अन्वयः कारणत्वे अन्वयः पूर्व अर्थोपस्थापक ज्ञानविषय शब्दवृत्ति ज्ञानकारणत्वम् इत्यत्र शब्दवृत्ति कारणत्वम् वृत्तिशब्दस्य कुत्र अन्वयः कारणत्वे अन्वयः ज्ञाने मया तावत् ज्ञाने अन्वयः इति पूर्वं पाठितम् अवगतं वा भेदम् अवगच्छसि वा शब्दनिष्ठं यत् बोधकारणत्वं तथा च उपस्थितौ शाब्दबोधहेतुत्वनिवेशे एतत्कल्पे प्रयोजनाभावेन तज्ज्ञानस्य तादृशोपस्थितिजनकत्वेपि शक्तित्वाक्षतेः बोधकशब्दस्य शब्दत्वेन निवेशाच्च अपभ्रंशस्यापि संग्रहः इति भावः ननु वाक्यशक्तिवादी मते संसर्गरूपवाक्यार्थस्य नानात्वात् तद्भेदेन शक्त्यानन्त्यं पदवृत्त्या वाक्यशक्तिं विनापि वाक्यार्थबोधनात् वाक्यशक्तिग्रहस्य तद्धेतुतायां व्यभिचारः इति वेरे विषयः तथा च उपस्थितौ
हेतुत्व निवेशे एंग उपस्थितिः वाक्यादर्थोपस्थितिः उपस्थितौ शब्दहेतुत्व निवेशे एतत्कल्पे प्रयोजनाभावेन तज्ज्ञानस्य तादृशोपस्थित्यजन अजनकत्वेपि शक्तित्व अक्षतेः पश्यात् कस्य ज्ञानस्य इति उक्तम् तज्ज्ञानस्य तादृशोपस्थित्यजनकत्वेपि अवगतं वा ज्ञानस्य शक्तित्वं न सोन्न पर्कसिल अदु उपचारं वच्चनल्ल यद्यपि किमर्थं ज्ञानं शक्तिः इति उच्यते इत्युक्ते नो इदानीं तावत् शाब्दबोधं प्रति कारणत्वं यस्मिन् विद्यते पश्यतु शाब्दबोधं प्रति कारणत्वं यस्मिन् विद्यते तस्मिन्नेव किल शक्तिः अङ्गीकर्तव्या इदानीं शाब्दबोधं प्रति कारणत्वं तावत् शब्दे विद्यते इति यदि स्वीकुर्मः तर्हि फ्रेञ्च् शब्दे अपि विद्यते परन्तु मम प्रयुक्तात् फ्रेञ्च् वाक्यात् पदात् वा ज्ञानं न भवति किमर्थम् इति पृष्टे तत्र तादृशशक्तिः विद्यते इति ज्ञानं मम नास्ति अवगतं तर्हि शक्तिज्ञानमेव शक्तिः इति प्रयुज्यते मया उक्तं पूर्वं एवञ्च ज्ञानमेव मुख्यं कारणं त्वया बोधकता यत्र विद्यते सा एव किल शक्तिः एवञ्च बोधकता शब्दे विद्यते इति यदि ज्ञानं विद्यते तर्हि ज्ञानमेव बोधं प्रति इदानीन्तन शब्दबोधं प्रति कारणं भवति इति बोधकारणता ज्ञाने अस्ति इति कारणात् ज्ञानस्य शक्तित्वम् अस्ति अतः तदेव प्रयुक्तं तथा एव परन्तु केवलं ज्ञानं न तस्मिन् शब्दे तादृश कारणता विद्यते इति ज्ञानं स्यात् एवञ्च तज्ज्ञानमपि कारणं भवति इति कृत्वा तत्र शक्तिशब्दः अत्र प्रयुक्तः न स्वर्णपर्गणवन्दन् युक्तं चैतैत् विषयतासम्बन्धेन शाब्दबोधमात्रे वृत्तिज्ञानस्य लाघवेन हेतुत्वसिद्धेः इदानीं शाब्दबोधमात्रे इत्युक्ते सर्वेषु अपि शाब्दबोधेषु शाब्दबोधसामान्ये विषयतासम्बन्धेन वृत्तिज्ञानस्य हेतुत्वं सिद्ध्यति वृत्तिः न वृत्तिज्ञानं शक्तिज्ञानं कारणम् इदानीं विषयतासम्बन्धः इति उक्त्वा पश्यतु तत्र वृत्तयः तावत् तत्र तत्तच्छब्दनिष्ठा शक्तिः तावत् भिन्नभिन्ना विद्यते एवञ्च अनन्ताः भवन्ति परन्तु ज्ञानमिति यदि स्वीकुर्मः अनन्तवृत्तिविषयकं ज्ञानम् एकम् इति कृत्वा लाघवं भवति इति वदति सः अवगच्छसि वा पश्यतु विषयतासम्बन्धेन इत्युक्ते तस्मिन् ज्ञाने कस्मिन् ज्ञाने इत्युक्ते इदानीं प्रयुक्तशब्दविषयकं यत् ज्ञानं तत् ज्ञानं न अत्र अभिप्रेतं ततः पूर्वं शक्तिग्रहः इति वयं वदामः किल शक्तिज्ञानम् इति तत्र शक्तिज्ञानं विद्यते किल तस्मिन् ज्ञाने सा शक्तिः कथं विद्यते इत्युक्ते विषयः विद्यते एवञ्च विषयतासम्बन्धेन वृत्तिज्ञानं हेतुः वृत्तिज्ञानम् इत्युक्ते घटमानय इति शब्दे घटकर्मकं त्वत्कर्तृकमानय इति एतादृश बोधजनकत्वं विद्यते इति यत् ज्ञानं तस्मिन् ज्ञाने ताः सर्वाः अपि वृत्तयः कथं सन्ति विषयतया सन्ति इति कारणात् विषयतासम्बन्धेन विषयतारूपः सम्बन्धः कस्य विद्यते ज्ञानस्य विद्यते इति कारणात् एवञ्च तन्निष्ठ कारणता तावत् बहुविधा भवतु इत्युक्ते घटकर्मकम् आनयनम् इति एतादृश
एतादृश अर्थबोधं प्रति कारणत्वं घटमानय इति वाक्ये विद्यते पटकर्मकम् आनयनम् इति एतादृश अर्थबोधकत्वं तावत् पटमानय इत्यत्र एव विद्यते इत्येवं रीत्या तत्र शाब्दबोधानां भिन्नभिन्नत्वात् भिन्नभिन्नशाब्दबोधं प्रति कारणत्वमपि भिन्नभिन्नमेव भवति। एवञ्च तदेति अङ्गीक्रियते तदपेक्षया तादृश विविध तत्र कारणत्वानि सन्ति किल, तानि सर्वाण्यपि ज्ञाने तावत् विषयाः सन्ति इति कारणात् विषयतया सम्बन्धः ज्ञाने तेषां भिन्नभिन्नानाम् अस्ति इति कारणात् ज्ञानं शक्तिः इति कल्पनं तावत् लाघवात् स्वीकर्तव्यम् इति वदति। एवञ्च किमर्थम् इत्युक्ते शाब्दबोधसामान्यं प्रति इत्युक्ते इदानीं तदपि अङ्गीकर्तव्यं। पश्यतु, कश्चन पृच्छति, किं पृच्छति? घटकर्मकम् आनयनम् इति एतादृशशाब्दबोधं प्रति कारणत्वं कुत्र विद्यते इति पृष्टे तत्र घटमानय इति तस्मिन् विद्यते इति वक्तव्यं। पटमानय इति एतादृश शब्दबोधं प्रति कारणत्वं कुत्र विद्यते इति पृष्टे पटमानय इति वदेयं। परन्तु यत्किञ्चिदर्थविषयकशाब्दबोधं प्रति कारणत्वं कुत्र विद्यते इति पृष्टे यत्किञ्चित् शब्दे विद्यते इति कथनापेक्षया यत्किञ्चित् मास्तु, अत्यन्तम् अस्पष्टं भवति। तत्तत् शब्दविषयकज्ञाने विद्यते इति यदि वदामः तर्हि लघु भवति। अतः एव शाब्दबोधमात्रे इति उक्तम्। इत्युक्ते सामान्य शाब्दबोधं प्रति किं कारणम् इति पृष्टे कस्मिंश्चित् अथवा तत्तच्छब्दे तादृशकारणता विद्यते इति ज्ञानं यदि स्यात् तर्हि शाब्दबोधः सामान्यतया शाब्दबोधः भवति इति वक्तुं शक्नुमः। अवगतं वा? अतः सामान्यशाब्दबोधविषये एतत् युक्तमेव इति वदति। विशिष्य यदि अहं पङ्क्तिरीत्या पठामि, अत्रापि एकैकस्मिन्नपि वाक्ये पुनः पुनः आक्षेपाः बहवः भवेयुः। व्याख्यानुरोधेन वक्तव्यं, तदहं त्यजामि। युक्तञ्चैतत् विषय तत्र शाब्दबोधमात्रे वृत्तिज्ञानस्य हेतुत्वं सिद्ध्यति इति पठतु। शाब्दबोधमात्रे वृत्तिज्ञानं, शाब्दबोधसामान्ये वृत्तिज्ञानं लाघवेन हेतुः भवति। कथम् इत्युक्ते विषयतासम्बन्धेन वृत्तिज्ञानस्य तत्र तैस्तैः तत्र कारणत्वैः साकम् अस्य ज्ञानस्य विषयतारूपः सम्बन्धः, विषयित्वरूपः सम्बन्धः सोल्नोल्ल्या तेषां किं तासां वृत्तीनां ज्ञानेन साकं विषयतया सम्बन्धः अस्ति। एते सर्वेपि विषयाः। अतः विषयतासम्बन्धेन शाब्दबोधमात्रे वृत्तिज्ञानस्य लाघवेन हेतुत्वसिद्धेः। अवगतं? विवेचितं चैतत् भूषणे इति पाठितं। बहु विद्यते अत्र। पश्यतु, ननु वाक्यार्थस्य अपूर्वत्वात् कथं तत्र शक्तिग्रहः इत्याशङ्क्य आह अर्थ इति वाक्यस्य इति शेषः। अनन्तरं पश्यामः।